भ्रुकुटीकुटिलातस्य ललाटफलकातृतं कालीकरालवदना शिपाशनी पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दृगसंसारसागरशकुलोद्भान् रमां देहि मनोवृत्तानुसारिणीं तारिणीं दृगसंसारसागरशकुलोद्भान् विचित्रखड्वाङ्गधरा नरमाला विभूषिता दिवी चर्मपरिधाना शुल्कमांशाति भैरवा पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दृगसंसारसागरशकुलोद्भान् पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दृगसंसारसागरशकुलोद्भान् अतिविस्तारवदनाजयबालानभेदनानिमगनारक्तनयनानादापुरततिमुखा पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दृगसंसारसागरशकुलोद्भान् पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दृगसंसारसागरशकुलोद्भान् सा वेगेनाभिपतिता घातयन्ति महासुरान् सैन्ये तत्र सुरारेणामविश्य तद्बलं पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दृगसंसारसागरशकुलोद्भान् पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दृगसंसारसागरशकुलोद्भान् पार्श